ततो योद्धा परिश्रांतं समरे चिंतया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं देवतश्च समागम्य द्रष्टुं भ्यागतो रणम् उपगम्या ब्रवीद राम मागस्त्यो भगवास्तदा राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वानरीन वत्स समरे विजयेष्यसे आदित्य हृदयं पुण्यं सर्वशत्रु विनाशनम् जयावहं जपं नित्य मक्षयं परमं शिवम् सर्वमंगलमांगल्यं सर्वपाप प्रणाशनं चिंताशोक प्रशमन मायुर्वर्धनमोत्तमं रश्मिमन्तं समुद्यन्तं देवासुर नमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम् सर्वदेवात्मको ह्योषा तेजस्वी रश्मिभावनः एष देवासुरगणांलो कानपाती कभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपांपतिः पितरो वसवः साध्या अश्विनो मरुतो मनुः वायुर्वह्निः प्रजाः प्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदश्वः सहस्रार्चिः सप्त सप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस् त्वष्टा मार्तण्डकुंशुमान् हिरण्यगर्भः शिशिरस्ता पनो हस्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋगयजोः सामपारगः घनवृष्टिरपां मित्रो
विन्ध्य वीथि प्लवङ्गमः आतपी मण्डले मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्र ग्रह ताराणा मधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन नमोस्तुते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जय भद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते ब्रह्मेशानाच्युतेशाय सूरायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमग्नाय शत्रुघ्नाय मितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय हरये विश्वकर्मणे नमस्तमोऽभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तमेव सृजति प्रभु पायत्येष तपत्येष वर्षत्येष गभस्तेभिः सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देवाश्च क्रतुवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु परं प्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्न वसीदति राघव
पूजयस्वैन मे काग्रो देवदेवं जगत्पतिं एतत् त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यति। अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि एव मुक्ता ततो गस्त्यो जगाम स यथा गतम्। एतच्छ्रुत्वा महातेजा नष्ट शोको भवत् तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान्। आदित्यं प्रेक्ष्य जपत्वेदं परं हर्षं वाप्तवान्। त्रिराजं शुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा जयार्थे समुपागमत् सर्वयत्नेन महता वृत अस्तस्य वधे भवत्। अथ रविरवदन्निरीक्ष्य रामम् मुदितमनाः परमं प्रहिष्यमाणः निश्चरपति संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति।